वार्तां श्रोतुं भवतां भवतीनां च स्वागतम् अभिनन्दनम्। मित्राणि, साम्प्रतं वार्ताः श्रूयन्ताम्। भारतात् स्वदेशी डोम निर्माणम्। नवदेहली। हमासुग्रैः स्फोटिताः क्षिपणयो भूमिस्पर्शात् पूर्वं पतनद्वारा विश्वस्य लक्ष्यम् आकृष्टम्। इस्रेली जनानां प्राणरक्षणं कृतम् आयरन डोम शीघ्रं भारतेऽपि निर्मास्यते। पार्श्वे विद्यमाने चीना पाकिस्तान विषये भारतम् इस्रेल रीत्या स्वदेशी वायुरक्षण व्यवस्थायाः अभिवृद्धि कार्यम् आरभत। इस्रेल देशस्य आयरन डोम मितिः 70 किलोमीटर चेत् भारतस्य वायुरक्षण व्यवस्था 50-30 किलोमीटर दूरात् आगतं शत्रुः अस्त्रं विनाश्य पातने सामर्थ्ययुतं भविष्यति। चीन पाक सीम्नि विद्यमानस्य शत्रूणाम् आक्रमणे भारतस्य प्रतितन्त्रम् एतत् भविष्यति। एतत् इस्राएल आयरन डोम अपेक्षया शक्तिशालिनः स्वदेशी वायुरक्षण व्यवस्था भविष्यति इति ज्ञायते। 20,000 कोटि रूप्यक व्ययेन कुशनाम्नि एतस्य अभिवृद्धिं भारतस्य सैन्यरक्षण विभागः कुर्वन् अस्ति। 5 वर्षाभ्यन्तरे एतत् कार्यान्वयी भविष्यति। श्रोतारः, अग्रे सरामः। अधिकारी गृहेषु लोकाक्रमणम्। बेंगलुरु आयापेक्षया अधिक स्वत्वस्य संग्राहकेभ्यः सर्वकारीय अधिकारिभ्यः लोकायुक्त विभागः पुनः अपि सिंहस्वप्नः सञ्जातः। सोमवासरे प्रातःकाले एव त्वरा कार्याचरणं कृतवन्तो लोकारक्षकाः 11 मण्डलानां 17 अधिकारिणां सम्बद्धेषु 69 स्थलेषु एकदा एव आक्रमणं कृत्वा शोधकार्यम् अकुर्वन् निश्चितरीत्या विषयं प्राप्तवन्तो लोकायुक्त आरक्षकाः। आयापेक्षया अधिकं स्वत्वं सङ्गृहीतवताम् अधिकारिणां लक्षान्तरूप्यकैः स्वर्णभरणैश्च सहात्य 35.54 कोट्यधिकमूल्ययुतं स्वत्वं वशीकृतवन्तः। बेंगलुरु, तुमकुरु, मंड्य, चित्रदुर्ग, बेलगावी, हावेरी मण्डलेषु आक्रमणं कृतं। पूर्वम् उत्कोचस्वीकरणे बद्धौ द्वौ अधिकारिणौ इदानीं पुनश्च समस्यायां पतितौ। श्रोतारः, अग्रे सरामः। अमेरिकायां भूशुण्डी आक्रमणम्। वाशिंगटन। गोलकास्त्रक्रमणात् अमेरिका पुनश्च भीता। अमेरिका देशस्य मैने लेविस्टन प्रदेशे गोलकास्त्रक्रमणेन 22 जनाः मृताः, माकिं 60 जनाः व्रणिताः। नैकेषां स्थितिः गभीरा भूत्वा मृतानां संख्यायाम् आधिक्यं भवेत्। द्वयोः स्थलयोः 6.5 अर्थात 7.5 किलोमीटर अंतरं वर्तते। स्थलीय माध्यमानुसारं लेविस्टन नगरे रेस्टोरेंट बैलिंग अल्ले मध्ये भूशुण्डी प्रयोगं कृतवन्तं रॉबर्ट कार्ड इति आरक्षकाः अजानन्। एतस्य चित्रं मुखपुस्तिकायां स्थापयित्वा तस्य विषये ज्ञातारो त्वरया आरक्षक विभागं सम्पर्कं कुर्युः। एतस्य अन्वेषणे रताः आरक्षकाः मैने काउंटी मध्ये जागरां दत्तवन्तः। लेविस्टन नागरिकाः गृहात् बहिः नागन्तुं सूचिताः। एतद्विषये प्रत्येकमपि वार्ता अध्यक्षाय दीयमाना वर्तते। रॉबर्ट भूशुण्डी प्रयोगस्य प्रशिक्षणं ददत् अवर्तत। द्विवारं विच्छेदनं प्राप्तवान् अयं त्रिपुत्रैः युतो वर्तते। निवृत्त सैन्याधिकारी अयं कुटुंब दौर्जन्य प्रकरणे बन्धितः मानसिकास्वस्थः सन् चिकित्सां प्राप्तवान् आसीत्। श्रोतारः, अग्रे सरामः।
राष्ट्रीय एकता दिनाचरणम् एकता नगरम भारतैकता दिनं गुजरातस्य एकता नगरे आचरितं भारतस्य प्रथम गृहमन्त्रिणे वल्लभभाई पटेल सरदार वल्लभ भाई पटेलस्य जयन्त्याचरण संदर्भे प्रधानी श्री नरेंद्र मोदी एकदा प्रतिमायै पुष्पाञ्जलिं समर्पयत्। कार्यक्रमे 100 कोटि रूप्यकाणां विविध योजनाः 100 कोटि रूप्यकाणां विविध योजना उद्घाटयत् तथा शिलान्यासम् अकरोत्। आदेशे एकता धावनम् आयोजितम्। केंद्रीय गृह मंत्री अमित शाह नवदेहल्याम् एकता धावनाय हरिध्वजम् अदर्शयत्। श्रोतार अग्रे सरामः। अष्टषष्टि साधकेभ्य राज्योत्सव प्रशस्ति बेंगलुरु। अष्टषष्टितम कर्णाटक राज्योत्सवस्य शुभ संदर्भे कर्णाटक प्रान्तस्य विविध साधकानां चयनं कृत्वा कर्णाटक राज्योत्सव प्रशस्ति प्रदानस्य परिपाठे कर्णाटक राज्ये वर्तते। तद्वत् अस्मिन् वर्षेऽपि विविध क्षेत्रेषु कृत भूरि परिश्रमान् साधकान् चित्वा राज्योत्सव समारंभे राज्यस्य मुख्यमंत्री प्रशस्तिभिः पुरस्कृतवान्। इसरो संस्थाया मुख्य विज्ञानी एस सोमनाथ रंगभूमि क्षेत्रे चिदंबरराव जंबे यक्षगान प्रकारे के लीलावती बैपडिताय चलचित्र क्षेत्रे डिंगरी नागराज जनार्दन साहित्य क्षेत्र सी नागण सुब्बू होलया पत्रिकोद्यमे दिनेश अमीनमट्टू माया शर्मा एतान संयोज्य अष्टषष्टि साधकाः दत्त संस्था राज्योत्सव प्रशस्त्या पुरस्कृता। देशे कर्णाटक आंध्र प्रदेश तमिलनाडु केरल मध्य प्रदेश पंजाब छत्तीसगढ़ हरियाणा राज्येषु राज्योत्सवः आचर्यते। चंडीगढ़ पुदुचेरी लक्षद्वीप अंडमान निकोबार द्वीप च एतद्दिने प्रशासित केन्द्राणि जातानि। श्रोतारः अग्रे सरामः। हृदयाघातेऽपि जनजीव रक्षणं भुवनेश्वरम्। ओडिशा प्रान्तस्य शरणगडतः भुवनेश्वरं प्रति गच्छतो स्वायत्त लोकयानस्य चालकः मध्ये मार्गं हृदयस्तम्भनं प्राप्नोत्। तथापि सः समयप्रज्ञया 48 जनानां जीवरक्षणम् अकरोत्। कंदमहल मण्डलस्य पबूरिया ग्रामस्य समीपे यानचालके हृदयवेदना दृष्टा। अनुक्षणं सः लोकयानं पार्श्वे विद्यमानां भित्तिम् आश्रित्य स्थगितवान्। एतेन सह सम्भवनीयं मार्गापघातं न्यरुणत्। सना प्रधान नामकोऽयं चिकित्सालये नियमाने मध्ये मार्गं हृदयस्तम्भनात् मृतः। स्वल्प समयानन्तरम् अपरचालकः यानं गम्यस्थानं भुवनेश्वरम् अनयत्। श्रोतारः अग्रे सरामः। अमृत कलश यात्रारब्धः। बेंगलुरु राष्ट्र राजधान्यां नवदेहल्यां प्रचाल्यमानायै अमृत कलश यात्रायै कर्णाटक राज्यात् कलश धृतं विशेष रैल यानं ह्यः प्रस्थानम् अकरोत्। स्वातन्त्र्यामृत वर्षस्य स्मरणे देहल्याः राष्ट्रीय युद्ध स्मारक समीपे अमृत वाटिका नाम्नि उद्याने देशस्य प्रतिकोणतः आनीतानि मृत्तिका सस्य सहितानि च 750 कुण्डलेषु देहलीं नीतानि। तानि तत्रोद्याने आरोप्यन्ते। एकं भारतं श्रेष्ठं भारतं संकेतरूपेण एषा अमृतवाटिका विराजिष्यते। श्रोतारः अग्रे सरामः। नीता अंबानी विश्वनायकत्वम्। नवदेहली समाज सेवार्थम् इति रिलायंस संस्थायाः सेवा संगठनस्य संस्थापिका नीता अंबानी इदानीं विश्वनायक प्रशस्तिम् अलभत। देहल्या यूएस इंडिया स्ट्रैटेजिक पार्टनरशिप फोरम प्रशस्तिम् एतां दत्वा पुरस्करोत्। नीता अंबानेः नेतृत्वे रिलायंस सेवा संस्था
लक्षावधि भारतीयानां जीवनोपरि भारतीयानां जीवनोपरि उत्तम प्रभावम् अजनयत् इति पूर्वम् असूचयत्। अग्रे सरामः। केरल राज्ये स्फोटः। तिरुवनन्तपुरम कोच्चि प्रदेशस्य समीपे प्रार्थना मन्दिरे स्फोटः द्वयोः मरणस्य कारणम् अभूत्। अस्यां दुर्घटनायां 50-अधिकाः व्रणिताः ते सम्प्रति भीषक्भिः चिकित्स्यमानाः सन्ति। केषाञ्चित् स्थितिः गम्भीरा। डोमिनिक मार्टिन नामकः कश्चन अहमेव स्फोटं कृतवान् इति आरक्षकान् अवदत्। भानुवारे जातायाः दुर्घटनायाः मूल कारणं किम् इति अन्वेषणः प्रवर्तते। इस्रेल देशे प्रवर्तमानस्य युद्धस्य स्फोटेन परोक्षः सम्बन्धः स्यात् इति केचन ऊहितवन्तः। श्रोतारः अग्रे सरामः। श्रीलङ्कायां चीन नौका कोलंबो चीनदेशस्य नौकायै श्रीलङ्का सर्वकारो गवेषणायै अनुमतिं प्रादात्। दिनद्वये सा गवेषणे प्रवर्तिष्यते इति ज्ञायते। चीननौका गवेषणाव्याजेन गूढचर्यां करिष्यति इति भारतदेशः संशयते। तादृशस्य संशयस्य कारणं नास्ति। वयं चीननौकायाः सर्वाः क्रियाः सततं परीक्षिष्यामः इति श्रीलङ्काधिकारिणः आहुः। भारतदेशेन सर्वदा जागरूकेण भवितव्यं। चीनदेशः स्वप्रभावं सर्वेषु देशेषु प्रचारयितुं वाञ्छति। श्रोतारः अग्रे सरामः। अपेक्षितात् अधिकाः सूपकराः सूपस्य आस्वादं नाशयन्ति। इंडियाख्य घोषितः पक्ष समूह बहुनायकः स्वस्ति बहुशुदः सूप इव। बहुशुदः सूपः यान् आस्वाद्यो भवति इति जानन्ति अनुभव वृद्धाः। अत्रान्तरे सुभाषित रत्न भंडागारे संगृहीताः सूक्तिः इयम् उद्धृयते। अनायकेन वस्तव्यं न वसेत् बहुनायके। स्त्रीनायकेन वस्तव्यं न वसेत् बालनायके। अनायकेन वस्तव्यं न वसेत् बहुनायके। स्त्रीनायकेन वस्तव्यं न वसेत् बालनायके। प्रजाप्रभुत्वस्य अनुग्रहात् स्त्रीनायको देशोऽपि प्रगच्छति। वस्तूनं योग्यं च भवति इति वयम् अद्य पश्यामः। सम्प्रति मम अस्ति अक्षणौ पुरतः बहुनायकः पक्षसमूहः इंडियाख्यः। अत्र समूहे यावन्तः पक्षाः तावन्तो नायकाः। सर्वे नायकाः स्वबलीयस्त्वं साधयिष्यन्ति। मोदी विरोध एव एतान् एकीकरोति इति एतत्तु वास्तवम् एव। उक्ताः सर्वे नायकाः स्वराज्ये बलीयांसः किन्तु राष्ट्रीय स्तरे मोदी वर्यात् बलीयांसः इति वक्तुं कारणं न पश्यामि। व्यक्तिविशेषस्य इव देशविशेषेऽपि ताः सर्वे नायकाः स्वराज्ये बलीयांसः किन्तु राष्ट्रीय स्तरे मोदी वर्यात् बलीयांस इति वक्तुं कारणं न पश्यामः। व्यक्ति विशेषस्य इव देश विशेषस्यापि स्वकीयं वैशिष्ट्यम् अस्ति। भारतस्य वैशिष्ट्यं पुनः उज्जीवयितुं रक्षितुं च मोदी वर्य एव आलम्भूषणरीति वयं ब्रूमः। राज्यस्तरीयाः नायकाः राष्ट्रस्य स्वत्वं रक्षितुं शक्नुवन्ति वा न इति मनः शङ्कते। बहुनायकः पक्षसमूहो जेष्यति चेत् राष्ट्रार्थे जीविष्यति इति को ब्रवीति। अत्रान्तरे अखिलेशः इंडियाख्य पक्षसमूहात् बहिर्जीगमिष्यति इति वार्ता।
श्रोतारा अग्रे सरा जीव गोस्वामी विद्वान डॉक्टर एच.वी. नागराज वंगदेशस्य श्रेष्ठसु विद्वत्सु कविषु भक्तेषु चाग्रगण्य जीव गोस्वामी अयं महानुभावो रूप गोस्वामिनः शिष्यः चैतन्य महाप्रभो प्रभावेण श्री कृष्ण भक्ति प्रवहति स्म वंगदेशे तस्याः हरिभक्तेः प्रसाराय जीव गोस्वामिनः समस्तं सर्वस्वं निवेदितम् जीव गोस्वामी षोडशे शतमाने जीवति स्म तस्य जीवनकालः 85 वर्षाणि इति श्रूयते रामकेली नाम्नि ग्रामे तस्य जन्म अभवत् रूप सनातन गोस्वामिनोः कनियान् भ्राता अनुपमः जीव गोस्वामिनः पिता तस्य शैशव एव अनुपमो मृतः तथापि जीव गोस्वामी विद्याभ्यासं सततं कृत्वा वंग भाषायां संस्कृत भाषायां च परं विद्वत्त्वं लेभे नवद्वीपे तस्य अध्ययनं प्राचलत् ततस्तेन विष्णु भक्ति प्रचाराय जीवनं समर्पितम् वृंदावन क्षेत्रं गत्वा स तपस्तेपे ग्रन्थाश्च बहून् रचयामास मोघल चक्रवर्ती अकबरोहि तस्य दर्शनं लब्धवान् इति वदन्ति जीव गोस्वामिनां रचितानां ग्रन्थानां परिमितिः 18 महापुराण परिमितेः अधिका आसीत् तेन हरिनाम अमृत व्याकरणं च निर्मितं यस्मिन् संज्ञाः सर्वाः हरिनाम रूपाः सन्ति तत्र स्वराः सर्वेश्वराः कथ्यन्ते व्यञ्जनानि विष्णुजना इति च ह्रस्व इत्यस्य स्थाने वामन इति दीर्घ इत्यस्य च त्रिविक्रम इति संज्ञा एवं इतराः संज्ञाः अस्य संस्कृत व्याकरणस्य सूत्राणां पठनेन हरिनाम संकीर्तन पुण्यम् अपि लभ्यते धन्यो जीव गोस्वामी यः सर्वान् मनुष्यान् हरिभक्तान् अचिकीर्षन् तारा अग्रे पाकाक्रमणे योधः व्रणितः जम्मू बहुदिनानन्तरं पुनश्च जम्मू काश्मीर अन्ताराष्ट्रिय सीम्नः समीपे अपस्वरम् उत्थापितवन्तो पाकिस्तान सैनिकाः अक्टोबर 26 दिनाङ्के रात्रौ सप्तघण्टा कालं स्फोटकाक्रमणं कृतवन्तः अस्मिन् आक्रमणे कर्णाटक मूलीयं एस.आर. बसवराजं संयोज्य सीमरक्षकदलस्य 2 योद्धौ कश्चन नागरिकः च व्रणिताः अस्मिन् विषये वार्तां दत्तवती भारतीय सेना गुरुवासरे रात्रौ सपादेकवादने समये पाक रेंजर्स भारतस्य अर्निया प्रदेशेन सम्पृक्तस्य अन्ताराष्ट्रिय सीम प्रदेशस्य सेनाशिबिराणि लक्ष्यीकृत्य कोशाक्रमणं प्रारभन्त तदा केचन कोशाः जनवसतिप्रदेशान् प्रविश्य रजनीदेवी नामिका व्रणिता रात्रौ 4:10 समये पाक दलानि यान्त्रिक भूषुण्डीः उपयुज्य भारतस्य सेनाधीशि सततम् आक्रमणम् अकुर्वन् एतद् आक्रमणस्य प्रत्युत्तरं सीमारक्षणदलं दत्तवान् इति रात्रौ 3:00 समये पाक स्वस्य आक्रमणस्य स्थगनम् अकरोत् श्रोतारः अद्यतनीया वार्ता अत्रैव समाप्यते मिलामः पुनः भिन्नवार्ताभिः सह तावत् मङ्गलं भवतु जयतु संस्कृतं जयतु भारतं नमो नमः।